एक शृंगाल एक शृंगाल एक शृंगाल वनम गच्छति सह वनम गच्छति सह वनम गच्छति सह वनम गच्छति पिपासया बुभुक्षया पिपासया बुभुक्षया वनं गच्छति सः वनं गच्छति किञ्च करोति सः किञ्च करोति किञ्च करोति सः किञ्च करोति वामतः पश्यते पश्यते अग्रतः पश्यते पृष्ठतः पश्यते स्वेदः जायते स्वेदः जायते सा जायते सा जायते शीतः गच्छते शीतः गच्छते किमपि न लभते किमपि न लभते सातः गच्छते सातः गच्छते किमपि न लभते श्रान्तः जायते श्रान्तः जायते न जायते न जायते किञ्च पश्यति सः किञ्च पश्यति किञ्च पश्यति सः किञ्च पश्यति पश्यते द्राक्षालताम् पश्यति द्राक्षाफलम् उपरि लतासो द्रष्टते तत्फलम् द्रष्टते तत्फलम् तदौषधं तन्मुखे रसः जायते किञ्च करोति सः किञ्च करोति किञ्च करोति सः किञ्च करोति द्वारं पतति द्वारं पतति द्वारं पतति पुनः पुनः उत्पतति स्वेदः जायते स्वेदः जायते लभते द्राक्षाफलम् किञ्च पठयति सः किञ्च पठयति किञ्च पठयति सः किञ्च पठयति कामना द्राक्षाफलम् द्राक्षाफलम्
एवं कथयति पलायते एवं कथयति पलायते